साम्प्रतम अहं प्रार्थये राष्ट्रीय संस्कृत संस्थानस्य कुलपति महोदयं सह सर्वेभ्यः माननीय सांसदेभ्यः विद्यापीठ संस्थानस्य पुस्तकानि दद्यात् तावती अस्माकम् अत्यन्तं प्रियः प्रताप शकंडी महोदयः संस्कृतभाषी अस्माकं सर्वेषामपि अस्मिन् अवसरे मार्गदर्शनं करोति अस्मान् सर्वान् अपि उद्बोधयति श्रीमान् प्रताप शकंडी महाशयः करतलध्वनिना वयं महोदयस्य सम्माननं कुर्मः सः अस्मान् उद्बोधयति अनुरागीगणे विश्वे अस्ति ॐ भद्रं कर्णेवि शृणुयाम देवः भद्रं पश्येमाक्ष्यवीरेरत्रः स्थिरैरङ्गैस्तुष्टुवांसस्तनुभिः येषेम देवहितं यदायुः ॐ शान्ति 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 रत्नाकराधौतपदा हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यं वन्दे भारतमातरम् मञ्चासीन श्रीदिनेश कामतमहोदयः अस्माकं वरिष्ठमन्त्रिमहोदयः डाक्टर् हर्षवर्धनमहोदयः भक्तवत्सलशर्मा महोदय संस्कृतभारत्य प्रान्तीय अखिलभारतीय अध्यक्षमहोदयः पुनः हरे राम त्रिपाठी महोदयः मम पुरतः समुपस्थित सर्वे विद्वांसः सांसदः पत्रकाराः भगिन्यभ्रातरश्च सर्वेषां कृते अहं विनम्र अभिनन्दनं ज्ञापयामि वस्तुतः अहं संस्कृते न भीत्वान् मम आनुष्ठानिकशिक्षा प्रायः नास्ति कर्तुं केवलपण्डितानां शङ्गलाभबलेन यत्किञ्चित् वक्तुं प्रयासं करिष्यामि संस्कृतमातुः चरणे मम श्रद्धानिवेदनं करिष्यामि बहु त्रुटिविच्युति भविष्यति भवान् भवन्तः सर्वे अधिकांशसंस्कृतविद्वांसः जीवनव्यापी अध्ययन अध्यापन शोधकार्यं च कर्तुम् आगच्छन्ति अहमेकः सामान्यबालकः संस्कृतविषये मम श्रद्धा अस्ति संस्कृते मम अध्ययनं नास्ति अतः मम त्रुटिविच्युतिः बहुनि भविष्यन्ति क्षन्तव्यश् दासोम पण्डितानां विनम्रतापूर्वक अहं केवल मम भाविनीम स्वल्पेन शब्देन करिष्यामि किमपि अनेककार्यक्रममपि अत्र अस्ति अस्मिन् परिसरे पुनः पार्लमेण्ट् अपि चलति वस्तुतः संस्कृतं केवलेकभाषा अहं न चिन्तयामि संस्कृतं केवलेकभाषा न मानवनिर्मितभाषा भवति आङ्ग्लभाषा फ्रेञ्च् भाषा तथैव परन्तु संस्कृतम् एकभाषा न भवति संस्कृते अस्माकं राष्ट्रस्य प्राणस्पन्दनं भवति तस्मिन् एकदिने विद्वान् मिलित्वा एकभाषानिर्माणं कुर्वन्ति तथैव संस्कृतभाषायाः निर्माणं न भवति अस्माकं सारा वैश्विकशक्तिसङ्घातः संस्कृतभाषायाः निर्गमनं भवति कस्मिक् एनर्जि तथा विश्वस्य घूर्णनं भवति अक्षपथे विश्वस्य घूर्णं भवति सूर्यस्य चतुः पार्श्वे अपि विश्वस्य घूर्णं भवति परिक्रमणं भवति तस्मिन् समये शब्दनिर्गमनं भवति किं भवति ओंकारशब्दनिर्गमनं भवति इदानीं वैज्ञानिकानां सद्यतम आविष्कारः भवति नासा संस्था मध्ये तथैव अस्माकं विश्वस्य आलोकपरमाणुतः कम्पनं भवति प्रति प्रायः लक्षत्रयाणां लक्षत्रय किलोमीटर् पर्यन्तम् एक सेकेण्ड् मध्ये आलोकपरमाणु गमनसमये यत् सङ्घर्षः भवति शब्दनिर्गमनं भवति कस्मिन् शब्दः ओङ्कारः भवति अथवा अस्माकं चण्डीपुराणमध्ये यानि बीजमन्त्राणि सन्ति याङ् काङ् चाङ् टाङ् ताङ् राङ् तथैव शब्दानां निर्गमनं भवति तथैव समुद्रस्य प्रवाहः भवतु अथवा गोवत्साय हम्बारडि भवतु तेषां मध्ये प्राकृतिकशक्तीनां सङ्घर्षमध्ये तु या शब्दनिर्गमनं भवति तथैव संस्कृतभाषायाः आविर्भावः प्राकृतिक उपायेन संस्कृतभाषा सर्वाधिकप्राचीनभाषा सन्देहः नास्ति सर्वाधिकप्राचीनभाषा भूत्वापि सा इदानीं वृद्धा न भवति जनाः कथयन्ति संस्कृतभाषा मृता भाषा अस्माकं चिन्ताशून्यदायित्वहीनता वयं सर्वे प्रकटितवन्तः आङ्ग्लजनाः कथितवन्तः
परन्तु वयं स्वानमत तेषाम् अनुकरणं कुर्मः इति अत्यन्त घृण्य जघन्य निन्दनीयश्च। अस्माकं संस्कृतभाषा जीवनप्रदायिनी भाषा। स्मरामि अहं यदा प्रथमतः विधायकरूपेण अहं शपथं नेतुम् इच्छामि तदा कथितवान् संस्कृतेन शपथं नेतुम् इच्छामि इति लिखित्वा प्रोटेम् स्वीकृत्य पत्रं दत्तवान्, परन्तु सः अनुमतिः न दत्तवान्। मम दलस्य नेतारः कथितवन्तौ सार्धचतुर्वादनपर्यन्तं सङ्घर्षं कुर्वन्तु, अनन्तरं स्वीकरोतु, यदि सर्वकारः न स्वीकरोति भवान् स्वीकरोतु। अहं कथं किमर्थं ते कथयन्ति अस्माकं विधानसभायां व्यवस्थां नास्ति, केवलं हिन्दी आङ्ग्लभाषा अथवा उडियाभाषया शपथं नेतुं पारयति। अस्माकं रूल्स् आफ़् प्रोसिजर् मध्ये एतत् नियमः अस्ति। अहं कृतवान् किं रूल्स् आफ़् प्रोसिजर् अस्माकं संविधानात् उपरि वा? संविधानस्वीकृतभाषायां किमर्थं शपथं नेतुं न पारयति? पुनः प्रथमदिने अहं शपथं नेतुं न पारितवान्, द्वितीयदिने आगतं, पुनः चीफ़् मिनिस्टर् मया कृते एकः संवादः प्रेषितवान्। अहं तदा अस्माकं विधायकदलस्य नेता कार्यालये उपविष्टवान् विधानसभामध्ये, सः कथयति, अहं गतवान्, सः कथयति प्रतापबाबु कृपया शपथग्रहणं कुरु, तदा अलायन्स् अस्ति, अहं भवतः कृते सहायता कृतवान्, अतः भवतां दायित्वं भवति मया सहायता कर्तुम्। अहं गतवान् सहायता प्रश्नं नास्ति, अस्माकम् अधिकारः, राष्ट्रस्य अधिकारः, एकः विधायकः यदि एकः संविधानस्वीकृतभाषा भारतस्य नयि समग्रविश्वस्य गौरवभूता भाषायां शपथं नेतुं न पारयति, तर्हि मम मतदातानां सुरक्षा अहं कथं कर्तुं पारयामि? सः कथयति संस्कृतभाषायां शपथं नेतुम् अस्माकं संस्कृते शपथवाक्यं प्रिण्टेड् न आसीत्। अहं कथं पञ्चनिमेषात् मध्ये अहं प्रिण्टेड् शपथवाक्यम् आनयामि। तदा डाक्टर् प्रफुल्लचन्द्रमिश्रमहोदयः अस्माकं विश्वविद्यालयस्य संस्कृतविभागाध्यक्षः तस्मिन् समये संस्कृतभारत्याः तत्र प्रान्ताध्यक्षः आम् आम् अहं तेषां कृते दूरभाषां कृतवान्। सः एकः भारतस्य संविधानम् इति एकं पुस्तकम् आनीय उपविष्टवान्। तर्हि कथयति अस्माकं तु परम्परा नास्ति, सचिवानां परामर्शः न भवति, तर्हि अस्माकं सचिवमहोदयः आगत्य कथितवान्, विधानसभासचिवः, अहं जानामि संस्कृत उडियाभाषया जननी, परन्तु अस्माकं व्यवस्था नास्ति, किं करणीयम्? अहं कथितवान् भवान् किञ्चिदपि न जानाति, संस्कृतं न केवलं उडियाभाषया जननी, संस्कृतं भवतः अत्यन्तप्रिय हिन्दी आङ्ग्लो फार्सी भाषायामपि जननी, संस्कृत ग्रीक् लाटिन् भाषायामपि जननी। सः कथयति नहि नहि संस्कृत हिन्दीभाषायां जननी भवति, हिन्दीभाषायां जननी भवति, परन्तु लाटिन् ग्रीक् आङ्ग्लोभाषा जननी कथं भविष्यति? अहं कथयामि कृपया कर्गजं लेखनीं नीत्वा तत्र उपविशतु। अहं कथयामि एकसहस्र आङ्ग्लशब्दाः साक्षात् संस्कृततः आगच्छन्ति। अस्माकं मातृशब्दतः माटर् माटेर् लाटिन् ग्रीक् मध्ये गत्वा पुनः रूपान्तरं भवति मातृशब्दसंस्कृते। अस्माकं पीतर् शब्दतः प्रायः 50 वर्षात् पूर्वम् आङ्ग्लसाहित्ये पीटर् शब्दस्य प्रचलनम् आसीत्, दि बालड् आफ़् पीटर् गिलिगन् अहं पठितवान् विद्यालये। पीटर् किमर्थं ते तौ उच्चारणं कर्तुं नोपारयति, अतः पीतर् शब्दः साक्षात् पीटर् भवति। तेषां ध्वनिविज्ञानम् अत्यन्तम् अपूर्णं, फिलोलजि फोनेटिक्स् वेरि वीक्, अतः ते पीटर् कथयति। पुनः पाटर् पीटर् भूत्वा फादर् भवति, द्वितर्शब्दतः डटर् भवति, भ्रातर्शब्दतः ब्रदर् भवति, पथशब्दतः पात् भवति, पञ्चशब्दतः पञ्च भवति, मानवशब्दतः म्यान् भवति, गौशब्दतः कौ भवति। तर्हि सः कथयति कृपया न अग्रे सरतु, अहं स्वीकरोमि संस्कृतभाषा आङ्ग्लभाषा जनयति। नै संस्कृतभाषा अस्माकं समस्तविश्वभाषा जनयति, कथयति मास्तु अहं स्वीकरोमि। परन्तु अग्रिम वर्षे अहम् एक लेजिस्लेशन् आनयामि, संशोधनप्रस्तावः आगमिष्यति, संस्कृतभाषायाम् अपि शपथं नेतुं सर्वे पारयिष्यन्ति इति कथित्वा बहु कष्टेन अहम् उडियाभाषया शपथं नीतवान्। पुनः अहं वारं स्मारितवान्, परन्तु तस्य आग्रहः नास्ति, न मुख्यमन्त्री न वाचस्पति कोऽपि आग्रहं न प्रदर्शयति। अस्माकं एक डाक्टर् इन्दुलता दास इत्युक्ते एकः संस्कृतविद्वांस अध्यापिका अस्ति, सः तारादत्त महोदयानां पत्नी भवति, अस्माकम् IAS। सः एकवारं मत्कृते दूरभाषां कृतवती, कृपया आगच्छतु, इदानीं संस्कृतस्य सर्वनाशः भवति। किमर्थं? सः कथयति भवतः बहु कष्टेन
अस्माकं राज्ये कौन्सिल् मध्ये यदा अहं सभ्यरूपेण आसं तस्मिन् समये बहु चेष्टां कृतवन्तः वर्षद्वयं, परन्तु कौन्सिल् चेर्मन् महोदय कदापि सम्मतिः न दत्तवान्। अहं सङ्घर्षं कर्तुं प्रस्तुतं भवति, तर्हि अस्माकं गोपालभ्रातरः सर्वे सङ्घ मध्यते ये अध्यापकाः सन्ति, अहं वयं मिलित्वा एकं दृढसङ्घटनं कृत्वा एकदिने कौन्सिल् जनरल् असेम्ब्लि मध्ये भयङ्करं सङ्घर्षं कृतवान्। एकघण्टाव्यापकं अहं सारा विषयम् उपस्थापितवान्, तदनन्तरं प्रश्नोत्तरम् अभवत्, सर्वे स्वीकृतवान् स्वीकृतवन्तः यत् कौन्सिल् मध्ये प्लस् टु कौन्सिल् मध्ये छात्राणां कृते संस्कृतं मोडर्न् इण्डियन् लाङ्ग्वेज् भविष्यति। परन्तु यदा मधुसूदन् पाडी महोदय उच्चशिक्षाविभागस्य सचिवो अभवत्, सः एकं निर्णयं नीतवान्, अहं न ज्ञातवान् कौन्सिल् मध्ये संस्कृतं कथं मोडर्न् इण्डियन् लाङ्ग्वेज् भविष्यति। संस्कृतम् एक अन्सियन्ट् लाङ्ग्वेज्, अन्सियन्ट् मोडर्न् एकवारम् एकसमयेन कथं भविष्यति, विरोधाभासः भवति। तर्हि इन्दुलतादासः प्रफुल्लमिश्रः सर्वे मिलित्वा गत्वा कथितवान् कृपया ईदृशी भयानकनिर्णयं न नयति, सः न स्वीकृतवान्, पुनः मया कृते ते कथितवन्तः, अहम् आगत्य सर्वे मिलित्वा रात्रौ बैठकं कृतवन्तः, पुनः तस्मिन् परदिने वयं गतवन्तः। सचिवमहोदय उक्तवान् अरे चिन्तयतु, मोडर्न् लाङ्ग्वेज् भवति संस्कृतम् अथवा अन्सियन् लाङ्ग्वेज् भवति, अहं कथं भूत् शकते कथं विरोधाभासः भवति। अहं कृतवान् एकद्वादशवर्षीयबालिका तस्य ज्येष्ठ भगिन्या सह ग्रामे गमनसमये तृषातुरा भवति, एक नापीतपरिवारे तस्य भगिनी नीत्वा जलपानं कृतं, सः अनन्तरम् आगत्य कथयति मया जाति नष्टा, मया कुल नष्टा, भवान् किं भवती किं कृतवती। स आधुनिका अथवा रक्षणशिला, स कथयति रक्षणशिला, वयसः कति द्वादशवर्ष, एक अशीतिवर्षीया वृद्धा, तस्य पुत्र कथयति मा कृपया मत्कृते अनुमति दास्यतु, अहमेकं वर्णवासीबालिकानां सह विवाहः कर्तुम् इच्छामि। माता पृच्छति वर्णवासीबालिकानां शिक्षा, सः स्नातकोत्तर उपाधि प्राप्य इदानीं महाविद्यालये अध्यापकरूपेण कार्यं करोति, तर्हि चलतु अहं पश्यामि। वार्तालापं कृत्वा सः ज्ञातवती अत्यन्तचरित्रवती, सः कथयति विवाहः भविष्यति, विवाहदिने सर्वे ग्रामवासिनः विरोधं कृतवन्तः। सः कथयति किमर्थं विरोधं करोति, वनवासीबालिका ब्राह्मणपरिवारे भविष्यति, अवश्यं भविष्यति, मनुमहाराजेन उक्तम् अन्त्यादपि परो धर्म स्त्रीरत्नं दुष्कुलादपि, अहम् अवश्यं स्वीकरोमि। सा आधुनिका अथवा रक्षणशिला, विचारदृष्ट्या औट्लुक् दृष्ट्या सा आधुनिका, तथैव अस्माकं भारतीयसंस्कृतिः सर्वाधिकप्राचीना, परन्तु वृद्धा न भवति, हिमालयवृद्धा वा भवति वा, नित्यनवीन, तथैव अस्माकं संस्कृतभाषा नित्यनवीना, कदाचित् वृद्धा भवितुं न पारति, मृता भवितुं न पारति। ब्रजेन्द्रनाथशिलमहोदयेन एकं पुस्तकेन लिखितम्, इण्डिया इस् एवर् एजिङ्ग् बट् नेवर् ओल्ड्, अनन्ततारुण्यस्य अक्षयतेजसा अस्माकं संस्कृतमाता इदानीमपि विराजितम् अस्ति। सः कथयति आधुनिकभाषाणां बहुविध वैशिष्ट्यः सन्ति, अहं कथयामि कृपया कथयतु। सः कथयति सैण्टिफिक् लाङ्ग्वेज् भवति, अहं कथयामि तर्हि सर्वाधिक अन्सैण्टिफिक् लाङ्ग्वेज् भवति आङ्ग्लभाषा, अहं कथं लिखतु एक सः लिखति जि एच् ओ टि ऐ किम् उच्चारणं भविष्यति, घोटि घोति अपि भवितुं पारति, अहं कथयामि फिस् भवति, कथयति कथं महोदय राप् शब्देन जि एच् हसन्त् भवति, वुमेन् शब्देन ओ इ भवति, स्टेशन् शब्देन टि ऐ हसन्त् भवति, फिस् भवति, उच्चारणे कोऽपि नियमं नास्ति, पि यु टि पुट् भवति, बि यु टि बट् भवति, परन्तु अस्माकं संस्कृतलेखनानुसारम् उच्चारणं भवति, सर्वाधिकवैज्ञानिकभाषा। सः कथयति भाषाणां भाषा नमनीयभाषा भवति, विज्ञानसम्मता भवति, आधुनिकभाषा नमनीया भवति, तर्हि संस्कृतभाषा सर्वाधिकनमनीया भाषा, कमनीया भाषा, सङ्गीतमयी भाषा। सः कथयति कथम्, अहं कथं प्लीस् रैट् मु राम रास्तरे घरकु जाउचि उडिया भाषा, आङ्ग्लभाषा किं भविष्यति राम इस् गोयिङ्ग् होम् बै रोड्, समर्थबोधक एकं वाक्य परिवर्तनं कृत्वा कथयति, सः कथितुं न पारयति, इस् राम गोयिङ्ग् होम् बै रोड् इट् बिकम्स् अ क्वश्चन्, बहु प्रचेष्टां कृत्वा सः कति न भवितुम् अर्हति, राम मार्गेण गृहं गच्छति व्याकरणदृष्ट्या शुद्धं, राम गृहं गच्छति मार्गेण शुद्धं, मार्गेण राम गृहं गच्छति शुद्धं, गच्छति राम मार्गेण गृहं, गृहं गच्छति राम मार्गेण, चतुर्विंशति प्रकारेण अहं वाक्यघटनं कृतवान्, सर्वमेव शुद्धं, कस्मिन् भाषा सर्वाधिकनमनीया कथयतु। तर्हि सः कथयति महोदयः
यदा संस्कृत उन्मूलनं निमित्तं वयं निर्णयं नेष्यामः भवतः कृते अवश्यं परामर्शं करिष्यामः. अहं गतवान् इदानीम् उत्कलप्रदेशे यः कोऽपि महापुरुषं नास्ति मया सह परामर्शं कृतं न कृत्वा ईदृशं निर्णयं नेतुं पारयति. परन्तु संस्कृतस्य उत्पाटनं भवतः अधिकारस्य बहिर्भूतं भवति, भवान् कर्तुं न पारयति. अस्माकं संस्कृतभाषा भारतस्य गौरवस्य कारणं भवति, अस्माकं राष्ट्रस्य आत्मा. यदि वयं संस्कृतं न जानीमः तर्हि रामायणं महाभारतं गीता भागवतं पञ्चदशी विवेकचूडामणि साङ्ख्यकारिका षड्दर्शनं किञ्चिदपि ज्ञातुं न पारयामः. एतानि सर्वाणि परित्यज्य किं संस्कृतभारतस्य ज्ञानं लाभं कर्तुं पारयामः वा? असम्भवम्. अतः आगच्छन्तु सर्वे मिलित्वा न केवलं संस्कृतस्य संस्कृतेन शपथं नेतुं प्रचेष्टां कुर्मः, प्रत्यघण्टाद्वयं संस्कृतेन स गतवान् घण्टाद्वयम् अहं संस्कृतेन वदामि, वास्तविकतया न वदामि, केवलं कार्यक्रमे वदामि मम परिसरं. यदि घण्टाद्वयं वयं प्रचेष्टां कुर्मः तर्हि राष्ट्रस्य बहु कल्याणं भविष्यति. यदेदा चरति सृष्टस्तत्र देवी तरोजनं, संस्कृतभारतीपक्षतः ईदृशं कार्यक्रमनिमित्तम् अहं तेषाम् अभिवादनं करिष्यामि. प्रेरणानिमित्तं तेषाम् ईदृशं महति कार्यं करोति. यदा यदि संस्कृतजनाः न वदिष्यन्ति तर्हि संस्कृतस्य पुनरुद्धारः भवितुं न पारयति. संस्कृतकथनमाध्यमेन संस्कृतस्य प्रचारप्रसारः भविष्यति ग्रामे ग्रामे नगरे नगरे वने वा विपिने सर्वत्र संस्कृतगङ्गायाः प्रवाहः भविष्यति. भारतस्य पापमोचनं भविष्यति, राष्ट्रस्य पुनरुद्धारः भविष्यति, राष्ट्रस्य गौरवप्रतिष्ठिता भविष्यति. अतः संस्कृतमाध्यमेन वयं भारतमातुः सेवा कर्तुं पारयामः इति कथित्वा विरमामि. जय संस्कृतं, जय भारतम्.